श्रीलक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिं आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे।
भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद सर्वजन्तूनाम् आधारं वरदं परम्
अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजं अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिं आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद् सर्वजन्तूनां आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजं अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिं आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद् सर्वजन्तूनां आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजं अभयप्रदमक्षरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिं आपदान्धवमच्युतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिद् सर्वजन्तूनां आधारं वरदं परम् अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितं अशेष दुख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजं
अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मीनारायणं भजे। अपारकरुणाम्बोधिम् आपदान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिद् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकं विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। इति श्री लक्ष्मीनारायणाष्टकं सम्पूर्णम्।